भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अष्टादशाध्याये गीतासारे अष्टादशश्लोकपारायणं करिष्ये। अर्जुन उवाच निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे। श्रीभगवानुवाच योगस्था कुरु कर्माणि सङ्गं दत्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समभूत्वा समत्वं योग उच्यते। कर्मेन्द्रियाणि संयम्य ध्यायस्ते मनसा स्मरन् इन्द्रियाणानि मूढत्वा मिथ्याचारः उच्यते। श्रद्धावान् लभते ज्ञानं तत्परा संयतेन्द्रियः ज्ञानं लब्ध्वा परं शान्तिः मचिरेणाग्निगच्छति। यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणं विगते च भयक्रोधो या सदा युक्त एव सः युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। दैवी एषा गुणमयी मम माया दुराचया मामेया